पूजयिष्यामि बालयिष्यामि जतनेन कलपन्तां पूजयिष्यामि। मृदं च मे वृद्धि च मे जतनेन गलवान्तां सत्यं च मे श्रद्धं च मे जगच्च मे दानं च मे विषमं च मे महच्च मे क्रीडाश्च मे मोदाश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे जतनेन गलवान्तां ऋतं च मे मृतं च मे यक्ष्मं च मे नाम यच्च मे जीवातुश्च मे दीर्घायुतं च मे नमितरं च मे भयं च मे सुखाश्च मे सुदिनं च मे जतनेन कल्पान्तां जन्ता च मे धरत च मे क्षेमश्च मे धृतिश्च मे विषमं च मे माह च मे सविश्च मे जात्रं च मे सुश्च मे प्रसूश्च मे शिरं च मे लयसश्च मे जतनेन कल्पान्तां सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमानश्च मे भागश्च मे द्रविडं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जनेन कल्पान्ताम् ऊर्क च मे सुनृता च मे पयाश्च मे रसाश्च मे घृतं च मे मधु च मे सागरिश्च मे सपष्टिश्च मे वृष्टिश्च मे जैत्यं च म औषधियं च मे जनेन कल्पान्तां रायश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुश्च मे प्रभुं च मे पूर्णं च मे पूर्तरं च मे कुय्यं च मे चितं च मे अन्नं च मे चक्षुश्च मे जनेन कल्पान्तां वेदं च मे वेदं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपतियं च मे हृदि च मे हृदि च मे कृपतिश्च मे कृपतिश्च मे मतिश्च मे सोमतिश्च मे जतनेन कल्पान्तां ॐ अग्निश्च मे इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पति च म इन्द्रश्च मे जतनेन कल्पान्तां मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे तुष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विषमे च मे देवा इन्द्रश्च मे जतनेन कल्पान्तां अगुं सुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मे उपागुं सुश्च मे जन्तरजाम्यश्च मे ऐन्द्रावायव्याश्च मे मैत्रावरुणश्च मे आस्मिनश्च मे प्रतिप्रधानश्च मे सुगरश्च मे मन्थे च मे जतनेन कल्पान्तां अग्निराश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे इन्द्राग्नाश्च मे महावैश्वदेवश्च मे मर्तीयश्च मे निष्कल्वाश्च मे सावित्राश्च मे सारस्वतिश्च मे पत्नीवातश्च मे हरियोजनश्च मे जतनेन कल्पान्तां अगुंसुश्च मे रश्मिश्च मे दाभ्याश्च मे धिपतिश्च मे उपागुंसुश्च मे जन्तरजाम्याश्च मे ऐन्द्रावायव्याश्च मे मैत्रावरुणश्च मे आस्मिनश्च मे प्रतिप्रधानश्च मे शुक्रश्च मे मन्थिश्च मे जनेन कल्पान्ताम् अग्निराश्च मे वैश्वदेवश्च मे ध्रुवश्च मे इन्द्राग्न्याश्च मे महावैश्वदेवश्च मे मर्तीयश्च मे निष्कल्वाश्च मे सवित्राश्च मे सारस्वत्यश्च मे पत्नीवातश्च मे हरियोजनश्च मे जतनेन कल्पान्तां सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमानश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जतनेन कल्पान्ताम् अग्निश्च म आपश्च मे विरुधश्च म औषधयश्च मे कृष्टपस्याश्च मे ग्राम्याश्च मे। पशवा अरण्याश्च मे बीतञ्च मे बीतिश्च मे भूतञ्च मे भूतिश्च मे जनेन गलबान्तां वासोश्च मे वसतिश्च मे कर्म च मे शक्ति च मे अर्ध च मे एम च मे इत्याच्च मे गतिश्च मे जनेन गलबान्तां अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पति च मे इन्द्रश्च मे चदनेन कल्पान्तां मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे मारुतश्च मे इन्द्रश्च मे तुष्टा च मे इन्द्रश्च मे मारुतश्च मे इन्द्रश्च मे विषमेश्च मे देवा इन्द्रश्च मे जदनेन कल्पान्तां पृथिवी च मे इन्द्रश्च मे अन्तरिक्ष च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे सामाश्च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जनेन कल्पान्तां अगुंसश्च मे रश्मिश्च मे दाभ्याश्च मे दिपतिश्च मे उपागुंसुश्च मे जन्तरजाम्याश्च मे ऐन्द्रावायव्यश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रधानश्च मे शुक्रश्च मे मन्त्रिश्च मे जनेन कल्पान्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्याश्च मे दिपतिश्च मे उपागुंसुश्च मे जन्तरजाम्याश्च मे ऐन्द्रावायव्याश्च मे मैत्रावरुणश्च मे अश्विनश्च मे प्रतिप्रधानश्च मे शुक्रश्च मे मन्त्रिश्च मे जनेन कल्पान्ताम् अग्निश्च मे वैश्वदेवश्च मे ध्रुवश्च मे इन्द्राग्न्याश्च मे महावैश्वदेवश्च मे मर्तीयश्च मे निष्कल्वाश्च मे सावित्राश्च मे सारस्वतिश्च मे पत्नीवातश्च मे हरियोजनश्च मे जनेन कल्पान्तां सुच्च मे चस्माच्च मे बाह्यभ्याञ्च मे द्रोणकालश्च मे ग्रावाणश्च मे धिग्वाणिश्च मे पूतभृतं च मे आधिवनीयश्च मे वृद्धश्च मे वृद्धश्च मे वृद्धश्च मे स्वगाकारश्च मे जनेन कल्पान्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवीश्च मे दितिश्च मे दितिश्च मे द्यौश्च मे अङ्गुलयः शक्रयो दिशश्च मे जनेन कल्पान्तां व्रतञ्च मे ऋतश्च मे तपश्च मे संवत्सरश्च मे अहोरात्रे उर्वृष्टि बृहद्रथन्तरिश्च मे जनेन कल्पान्ताम् एकश्च मे त्रिश्च मे त्रिश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकविंशतिश्च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे त्रयस्त्रिंशच्च मे जनेन कल्पान्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्याश्च मे धिपश्च मे उपागुंसुश्च मे जन्तरजाम्याश्च मे ऐन्द्रावायव्याश्च मे मैत्रावरुणश्च मे अश्विनश्च मे चतुश्च मे ष्टुश्च मे ष्टुश्च मे द्वादश्च मे द्वादश्च मे खोजश्च मे खोजश्च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टचत्वारिंशच्च मे जनेन कल्पान्ताम् त्रयश्च मे द्वितीयवाचश्च मे द्वितीयो हि च मे पञ्चविश्च मे पञ्चविश्च मे त्रिवशाच्च मे तुर्यवाचश्च मे त्रियो हि च मे जनेन कल्पान्ताम् षष्ठवाचश्च मे षष्ठो हि च मे उक्षाच्च मे रङ्गवाच्च मे नङ्गवाच्च मे धेनुश्च मे जनेन कल्पान्ताम् वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा। क्रतावे स्वाहा बसवे स्वाहा हरपतये स्वाहा हेनमुग्धाय स्वाहा मुग्धाय बैनगुंसिनाय स्वाहा बिनगुंसिनाय अन्त्यानाय स्वाहा हन्त्यानाय भुवनाय स्वाहा भुवनस्पतये स्वाहा आदिपतये स्वाहा प्रजापतये स्वाहा यन्तेनाज्यन्तस्य मनु ऊर्जे विचित्तं प्रजानां त्वाधिपत्याय आयुजनेन गलभान्तां प्राणोजग्नेन गलभान्तां चक्षुजग्नेन गलभान्तां गुंसर्जग्नेन गलभान्तां पिष्टोज्जनेन गलभान्तां जुन्योज्जनेन गलभान्तां मा अस्मोचरिजुचरिकचा साम च बृहद्दतन्तरञ्च सदेव अगन्मामृता अभुं प्रजापतेः प्रजा अभुं वेद स्वाहा। हरिः ॐ मा ॐ भुः ॐ भुवः ॐ स्वः ॐ स्वः ॐ भुवः ॐ भुः। हरिः ॐ मारीचं वाजं प्रपद्ये मानो जजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोतं प्रपद्ये वागोजः सहोजो मयि प्राणापानो यन्मिञ्चित् चक्षुषो मनसो पात्रेणं बृहस्पतिर्मे दधातु सन्नो भवत भुवनस्य स्पतिः। ॐ काया नक्षत्र अभूदूते सदा वृद्धः सख काया सचिष्ठाया वृत्ताकस्यो सत्यो मदानुगुं हिषो मदन्धसः दृणाद्य चारु जिब्बसु अभिखुणा सखेनामविता जरतृणाम्मा सतं भूयस्त्वभिः कया तन्ना उत्याभिप्रमन्दसे बृखन्न कया स्तोतृभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवन्ति जाम सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वात पवत गुं सन्नस्तपात सूर्यः सन्नः कनिक्रन्ददेवः पर्जन्यो अभिवर्गतु फलवत्यो अहानि सम्भवन्तु नः सगुं रात्रिः प्रतधीयतां मा सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रापूखाळा वाजसातो समिन्द्रा सोमा सुविता संजोः सन्नो देवी रविष्ट आपो भवन्तु पीतयि संयोरभिस्रवन्तु नः शौन पृथिवीनो भवनिचरान्निवेशनिचक्षाणः शर्मसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जुब्बहसे बतमोर्ष्यतस्य भाजयते हनः उस्तेरेव मादरः तस्मा अरङ्गमामवो यक्षक्षयाय जिन्वथ आपोजन् यथा चनः द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोक्षधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः साम शान्तिरेधि यतो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरुप्रजाभ्यो भयन्नः पशुभ्यः। ॐ धृते महामृष्यमा चक्षुसर्वाण्य भूतानि समीक्षतां मृतस्याः चक्षुसर्वाण्य भूतानि समीक्षतां मृतस्याः चक्षुसर्वाण्य भूतानि समीक्षा महेधृते त्रिगुं महाजोक्षि सन्दृशे जिव्या संजोषि सन्दृशे जिव्या सम्मा नमस्ते हर्षे शोचिके नमस्ते अस्ताचिके अन्यास्ति स्मात् पन्तु हेतयः पावको अस्मभ्यगुं शिवभव नमस्ते अस्तु विद्युते नमस्ते अस्तयत्नवे नमस्ते भगवन्नस्तो यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः। ॐ सुमित्र आन आप औषधयः सन्तु ध्रुवमस्मान् ज्येष्ठ वयं दस्मः तच्चुरदेवहितं पुरस्ताच्छुक्रमुचरस पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतं दीनाः श्याम शरदा शतं भूयश्च शरदा शतात। हरिः ॐ मा ॐ भुः ॐ भुवः ॐ स्वः ॐ स्वः ॐ भुवः ॐ भुः। हरिः ॐ मा स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पायाः। पृथिव्यां पय औषधीखु पयो दिव्यान्तरिक्षे पायोद्धाः पयस्वतिः प्रतिशः सन्तु महजां मा पिषो रराच्यमस विषो हस्ते विषो सोजस्य विषो ध्रुवोऽसि वैष्णवामसि विषविभ्येतव। ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता बसवो देवता रुद्राद्देवता द्वितीयाद्देवता मारुतो देवा देवता बृहस्पतिरिन्द्र देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नादि भवे भविष्य मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविक्रीडाय नमो बलविक्रीडाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतादमनाय नमो मनोनमनाय नमः। अघोरेभ्यो तो घोरेभ्यः घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तरुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम्। ॐ शिवो नामासे स्वादितिस्ते पिता नामस्ते अस्तु माहि गुंसेः निवर्त्याम्यायुखे नाद्याय प्रजननाय ईशभोगाय सुप्रजास्ताय सुवीर्याय विस्मानि देवसावितुर्दुरिता अनिपरा शवा यदवदतन्न आशोद्यौः शान्तिरान्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोक्षधयः शान्तिः बाणसपादायाः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः साम शान्तिरेधि यतो यतः समे हसेत्ततो नो अभयं गुरु सन्नः गुरु प्रजाभ्यो भयं नः पशुभ्यः। ॐ हरिः ॐ। ॐ पशुभ्यः। ॐ विश्वानि सवितुर्दुरिता निपराशुभ यद्भद्रं तन्न आशु। हरिः ॐ। अग्नियायाहि वीतये गृहाणनो हव्यदादये निहोता शस्सुबर्हिः अग्निमीले पुरोहितं यज्ञस्य देवमृत्युजं होतारां रत्नधातमम्। ॐ मिघैतोरित्वा वायवस्तदेवो वाह सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्याय धवामघ इन्द्राय भागं प्रजावतेरनमेव आयक्ष्मामापस्तेन ईशतमाघसगुंसो ध्रुव अस्मिन् गोपतौ स्याद्बाहभिर्जमानस्य पशून् पाहि। ॐ सन्नो देवीर्विषय आपो भवन्तु वेदै संयो रविस्रवन्तु नः। हरिः ॐ। सर्वेषां वा एकवेदानां गुंरसो यस्सां सर्वेषां मेमनमेतद्वेदानां गुंरसेनाभिकिञ्चति। हरिः ॐ। शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। यदक्षप्रभ्रष्टा मात्राहीनं चेत् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। बंद कर लीजिए। बोलिए सभी लोग। अनेन कृतेन रुद्राभिषेक कर्मणः श्री भवानी शंकर महारुद्रः प्रियतां न मम। ओम शाम्ब सदाशिव अर्पण मस्तु। ओम शाम्ब सदाशिवाय नमः। हरि ओम। ओम पयः पृथिव्यां पय ओषधीखु पयो दिव्यान्तरिक्षे पयोधाः पयस्वतिः प्रतिशः सन्तु महिजाम। हाँ दे दीजिए सभी लोग, थोड़ा थोड़ा चढ़ा देंगे। ये लोग थोड़ा थोड़ा चढ़ा दें, ये चढ़ा दीजिए थोड़ा थोड़ा दे दीजिए, ये लोग चढ़ा दें थोड़ा थोड़ा। हरि ओम। मा ओम पयः पृथिव्यां पय ओषधीखु पयो दिव्यान्तरिक्षे पयोधाः पयस्वतिः प्रतिशः सन्तु महिजाम। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मस्कराय च नमः, शिवाय च शिवतराय च। ओम शाम्ब सदाशिवाय नमः, सापरिवाराय नमः, सापरिकराय नमः। गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणप्रियमदङ्गमदापहारं वाराणसीं भज विश्वनाथं। शाम्ब सदाशिवाय नमः, सापरिवाराय नमः, सापरिकराय नमः। ये थाली खाली कर लो। हाँ दे दो, रख दीजिए यहीं रख दीजिए। खाली कर लो थाली। ओका उधर एक थाली है ना, खाली कर लो। उधर आरती करने वाला हमको दे दो, आरती करने वाला हमको दे दीजिए। और वहाँ तौली एक उधर उधर होगा, उधर एक तौली होगा, उसको हमको दे दीजिए। नहीं नहीं नहीं, वो जो दूध आपको दिखा था। पहने रहोगे। के साथ वहाँ चल दो। हाँ मनी मनी मां सुतबालः सर्वसुतबालो मणिबालस आश्विनः श्वेतः श्वेताक्षो रोष्टे रुद्राय पशुपते कृणाजामा अवलिप्ता रुद्रा नभोरूपाः पार्जान्याः। ॐ भूर्भुवः श्री श्याम सदाशिवाय नमः, सापरिवाराय नमः, सापरिकराय नमः। और नागराज सब एक एक करके उसको धुलो। हरि ओम ओम देवशेतवाशविदुः प्रसवेशिनोर्बाहुभ्यां पोखरो हस्ताभ्यां सरस्वती वाचो जन्तुरतन्त्रेयं। ओम भूर्भुवः श्री श्याम सदाशिवाय नमः, सापरिवाराय नमः, सापरिकराय नमः। ॐ सिञ्चन्ति परिखिञ्चन्ति सिञ्चन्ति पुनन्ति चासुरायैव प्रभैमदे किन्तो वदति किन्त्वः। ॐ भूर्भुवः श्री श्याम सदाशिवाय नमः, सापरिवाराय नमः, सापरिकराय नमः। जल आगे पीछे। नींद नींद तो नहीं लागली सवेरे। सबसे पहिले। वहाँ पे पूरा मक्खी लगेगी। बस हो गया नहीं। चलो बीच एक उठाए के इधर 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 एक उठाए पलटो। हाँ वो केना पकड़ो, वो बाहर पलना पड़ेगा। अरे ऐसे पलटो गिरावे तो उनका, नहीं तो बाल्टी उल्टी दे। हाँ ऐसे वहाँ पलटो, ठीक है। वहाँ बाल्टी अब रखिए इसमें सिरिंगी भी। राय दो उनका उधर एक हटवा दो, उधर भी देखो तो का करिए। पहले वो का उठाओ। ये फल और ये सब किनारे के सब उठा के हो रहा है उनका ये नीचे कर गिलास हटा दीजिए। ये बाल्टी सब उधर कर दीजिए। फल भी नीचे कर दीजिए। बीच में रखो। पहले रहो, पहले उसको भी शुद्ध किए, उसको भी शुद्ध किए। हाथ धुलो और वहाँ बैठो। बैठो वहाँ, चंदन चढ़ा दो। चलिए शंकर जी पर जो भी चढ़ेगा केवल यही चढ़ेगा बस। चलिए चंदन चढ़ाइए। हरि ओम मा ओम द्वांगंधर्वाय खन स्वामिन्द्र स्वाम बृहस्पतिः त्वामोखधि सोमो राजा विद्वान् क्षमादमुक्षत गन्धर्व स्वाभिश्वापसोः परिदधातु ईश्वरस्य दृष्टैजमानस्य परधीरशङ्गरीट इज्जितः मित्रवरुणोत्तरतः परिदधातु ध्रुवेण धर्मणः विश्वस्य दृष्टैजमानस्य परधि ऋष्यग्नरीट इज्जितः। ओम प्रसिद्धिअपसमनाजोनिमस्पृथिवीमग्ने सकुंसजमातभिष्टवं ज्योतिर्मान् पुनरासदो त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं मा जद्देवे क्षुत्रायुखं तन्नो अस्त्रायुखं मा। ओम श्रीगण्डचन्दनं दिव्यं गण्डाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यतां। चन्दनं विलेपयामि। चन्दनान्ते अलङ्कार्थे अक्षतान अक्षत चढ़ाइए। ओम अक्षन्नमे मदन्तः प्रियाय धूखदा स्तोखत स्वभानप्राणभिषयामति जो जान बिन्द्रते हरिः। अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाण परमेश्वर। अलङ्कार्थे अक्षतान् समर्पयामि। अक्षतान्ते हरि ओम मा ओम हरे प्रतिमोदं पुष्पवती प्रशुभरे प्रसुभरे ओम माल्यादीन सुगन्धीनि मालित्यादीनि प्रभु मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां। पुष्पं पुष्पमालां समर्पयामि। ओम देवतां साशिवाय नमः सापरिवाराय नमः सापरिवाराय नमः। बेलपत्र है थाली में। बेलपत्र चढ़ाइए। ओम कांडात कांडात परोर्हन्दे परुखः परुखस्परि एवानो दूर्वे प्रतनुसहस्रेण सतेन च दूर्वाङ्कुरान् सुहृतान् मृतान् माङ्गल्यप्रदान् आनेहितास्त्वं पूजार्थं गृहाण परमेश्वर। दूर्वाङ्कुरान् समर्पयामि, बेलपत्राणि समर्पयामि। ॐ नमो बिल्मिने च कपचने च नमो पारमिडे च परूथिने च नमः। श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रिधायुधं त्रिजन्मपापसंहारं बिल्वपत्राणि अर्पणं काशीवासिनिवासीनां कालभैरवपूजनं कोटिकन्या महादानं बिल्वपत्राणि अर्पणम्। ॐ सिन्धोरिव प्रध्वनेषु घनासवातप्रमियः पतयन्ति जभाः घृतस्य धारा अर्घो न वाजे काष्ठान् भिन्दन्नुर्मिभिन्नमानः। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यतां। सिन्दूरं विलेपयामि। सिन्दूरान्ते नानाप्रमलद्रव्याणि अबीरं चागुलालं चाचोवाचन्दनमेव च अबीरेण अर्चितो देवायतः शान्तिं प्रयच्छ मे। नानाप्रमलद्रव्याणि समर्पयामि। आवाहित देवी देवताभ्यो नमः। नानाप्रमलद्रव्याणि समर्पयामि। सुगंधित तैल इत्रं विलेपयामि। हरि ओम द्रुपदादिवं मुमुच्यानः शिवानस्नादो मलादिवपूतं पवित्रेण वज्यमापः शुद्धेन्दु मयनसः। ॐ त्र्यम्बकं यजामहि सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहि सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामुतः। ॐ यज्ञोपवीतं परमं पवित्रं उपहनामि। यज्ञोपवीतांत एकांगाचमनीयं जलं समर्पयामि। एक बार जल एकांगाचमनीयं जलं समर्पयामि। बाल्टी यहाँ से सब पहुँचा दे भैया, बाल्टी सब यहाँ गौशाला छोड़ के बाल्टी यहाँ किचन में चला दे। हरि ओम आरती हो जाए। हरि ओम मां धूरस धूर्वधुर्वन्दं धूर्वतं युष्मान् धूर्वतितं धूर्वयं वयं धुर्वामः देवानामशिवनितिमंसितं पपितमं देवहूतमं मा ओम अस्वच्छताभिषणासकनद्धूपयामि देवैजने पृथिव्याः मखायतवामगत्वा शीर्षणे अस्वच्छताभिषणासकनद्धूपयामि देवैजने पृथिव्याः मखायतवामगत्वा शीर्षणे मखायतवामगत्वा शीर्षणे। ॐ वनस्पतिरसोद्भूतो गण्डाढ्यो गन्धौतमः आघ्र्या सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपम् आघ्रापयामि। ओं भूर्भुवस्व आवाहित देवी देवताभ्यो नमः। धूपम् आघ्रापयामि। धूपान्ति धूपम् आघ्रापयामि। धूपान्ते हस्तौ प्रक्षाल्य हाथ धुल लीजिए सभी लोग थोड़ा थोड़ा। हाथ लगा लीजिए सभी लोग। हरि ओम मा ओम नाभ्या आसीदंतरिक्षगुं शेषणोद्यौ समृद्धापद्भ्यां भूमृदिशः श्रोता तथा लोकान अकल्पयन्ना नैवेद्यम निवेदयामि। नैवेदांते पंचाचमनीयम जलम 5 बार जल से दिखा करके उसी में डाल दीजिए। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्य मध्य नीचे करिए, हाँ। मध्य मध्य पानीयम उत्तरापुष्पम जलम समर्पयामि। ओम भूर्भुवः स्वः श्री श्याम सदाशिवाय नमः। सापरिवाराय नमः, सापरिकराय नमः। अध ओम यत्पुखेणाः विखादेवाजिनमदन् बसन्तो स्यासीदाज्याङ्ग्रीसमेतमः श्रद्धाभिः मुखवासार्थे एलां सफलताम्बूलपत्राणि समर्पयामि। श्री श्याम सदाशिवाय नमः। सापरिवाराय नमः, सापरिकराय नमः। कुछ दक्षिणा चढ़ा दीजिए। ओम दत्तं जत्परादानं जत्पूर्तं जाश्च दक्षिणाः तदग्निवैशवकर्मणः स्वर्देवेषु नो दधत। ओम हिरण्यगर्भगर्भस्थं हेमबीजं विभावशो अनन्तपूर्णफलदम्यतः शान्तिं प्रियक्ष मे। कृतायाः पूजायाः साद्गुणार्थे द्रव्यदक्षिणां समर्पयामि। श्री श्याम सदाशिवाय नमः। सापरिवाराय नमः, सापरिकराय नमः। अतः हस्तेन परिक्रमा हास्य परिक्रमा। यानि काञ्च पापानि जन्मान्तर्गतानि च तानि श्रवणानि विनश्यन्तु प्रदक्षिणां पदे पदे। हस्तेन परिक्रमां समर्पयामि। श्री श्याम सदाशिवाय नमः। सापरिवाराय नमः, सापरिकराय नमः। हस्तेन परिक्रमां समर्पयामि। अथ पुष्पांजलि प्रार्थयित। हाथ में पुष्प लेकर के पुष्पांजलि करें। हरि ओम मा ओम जनेन मयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नादेहनाकं महिमानः सचन्द्रपूर्वे साध्याः शान्तिदेवाः। ओम भूर्भुवः श्री श्याम सदाशिवाय नमः। सापरिवाराय नमः, सापरिकराय नमः। अथ पुष्पांजलिं समर्पयामि। नमस्करोमि, प्रणत प्रणमाम्यहम्। अथ आरार्तिक्यं प्राज्वाल ज्वालामालिन्यै नमः। जले ज्वाला थले ज्वाला ज्वाला प्रभृतमस्तके त्रैलोक्यव्यापिनी ज्वाला ज्वाला देवी नमोस्तुते। ओम भूर्भुवः ओम ज्वालाकरालमित्रगामाशेषाशुसूदनं त्रिशूलं पातिनो भीतिर्भद्रकाली नमोस्तुते। ओम भूर्भुवः श्री ज्वालामालिन्यै नमः। सभी लोग खड़े हो जाएं, खड़े होकर के आरती करेंगे भगवान भोलेनाथ की। हरि ओम मा ओम आरार्तिक्यं प्राज्वाल ज्वालामालिन्यै नमः, ज्वालामालिन्यै नमः। ओम चंद्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुख दग्निराजायत इदगुं हविः प्रजानानां मे अस्तु दशवीरगुं सर्वगणगुं स्वस्ताय आत्मा शनि प्रजा शनि पशु शनि लोकशन्यभय शनिः अग्निः प्रजां बाहुलां मे करोत्वन्नं पायोरेतो अस्मासु दत्त। ॐ जय शिव ओंकारा मन भज शिव ओंकारा ब्रह्मा विष्णु सदा शिव मेरे भोलेनाथ महाशिव अर्धांगे धारा। ॐ हर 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 महादेव एकानन चतुरानन पंचानन राजे बोले पंचानन राजे हंसासन गरुड़ासन हंसासन गरुड़ासन वृषवाहन साजे। ॐ हर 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 महादेव द्वैभुज चार चतुर्भुज। दस भुजयति सोहे भोले दस सोहे। तीनों रूप निरखता भोले जी का रूप संवरता त्रिभुवन जन मोहे। ओम हर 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 महादेव। अक्षमाला बनमाला मुंडमाला धारी बोल मुंडमाला धारी। चंदन मृग मद चंदा केसर तिलक सुगंधा भाले शुभकारी। ओम हर हर हर। श्वेतांबर पीतांबर बागांबर यांगे बोले बागांबर यांगे। सनकादिक प्रभुतादिक सनकादिक प्रेतादिक भूतादिक संगे। ओम हर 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 महादेव। कर मध्ये सुखमंडल चक्र त्रिशूल धरता बोले डमरू त्रिशूल धरता। जग करता जग हरता सुख करता दुख हरता जग पालन करता। ओम हर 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 महादेव। ब्रह्मा विष्णु सदाशिव जानतय विवेका बोले जानतय विवेका। प्रणवाक्षर के मध्य ओंकारेश्वर मध्य ये तीनों एका। ओम हर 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 महादेव। काशी में विश्वनाथ विराजे नंदे ब्रह्मचारी बोले नंदे ब्रह्मचारी। नित उठ भोग लगावत शिवजी का दर्शन पावत महिमायति न्यारी। ओम हर हर हर। त्रिगुण स्वामी जी की आरत जो कोई नर गावे भोले प्रेम सहित गावे। कहत शिवानंद स्वाम मन भजत हरि हर स्वाम मन वांछित फल पावे। ओम हर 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 महादेव। ओम जय शिव ओंकारा मन भज शिव ओंकारा मन रज शिव ओंकारा। शिव गले रुंडन माला शिव ओढ़त मृग छाला शिव पीते भंग प्याला शिव रहते मतवाला शिव पार्वती का प्यारा शिव ऊपर जलधारा शिव भूरि जटावाला। शेष पे गंग विराजे शेष पे चांद विराजे आसन मृग छाला। ओम हर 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 महादेव। ओम हर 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 महादेव। कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारम सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। सार्यं चावतस्नेक्तं मुनिना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापहं भक्त्या दीपं प्रयच्छामि। देवाय परमात्मने त्राहि मां निर्याघोराद्दीपो ज्योतिर्नमोऽस्तु। आरातिख्यं समर्पयामि जलेन शीतलीकरणम् आरातिख्यं ग्रहणं देवताभिवन्दनम् आत्माभिदं वन्दनम् अथ हस्तौ प्रक्षाल्य। ॐ। ले आए, आरती यहीं ले आइए। जलेन शीतलीकरणम आरातिक्यम ग्रहणम, आरती ले लीजिए। आरती इसी में रख दीजिए। आरती दिखाओ बाबू। चलिए सभी लोग फूल लेकर के खड़े हो जाइए, हाथ में फूल, उधर आरती दे दो उनको भी। चलिए हाथ में फूल लेकर के भगवान श्री भोलेनाथ जी से प्रार्थना करें। हरि ओम मां जनेन वयजन्ददेवास्तानि धर्माण प्रथमान्यासन्ना देहनाकं महिमानः सुचन्द्रद्रपूर्वे साध्याः शान्तिदेवाः। ॐ जटाटवीकलज्जल प्रवाह पापितस्थले गले वलम्बिलम्बितं भुजङ्गतुङ्गमालिका डमड्डमड्डमड्डमन्निनादवड्डमर्वयं चकार चण्डताण्डवं तनोतु नः शिवा शिव। जटाकटाह सम्भ्रमं भ्रमं निलिम्प निर्झरे बिलोलवे च वल्लरे विराजमानमूर्धनि धगद्धगद्धगज्ज्वलाललाटपट्टपावके किशोरचन्द्रशेखरे रतिः प्रतिक्षणं मम धराधरेन्द्र नन्दनी विलास बन्धु बन्धुरस्फुरद्दिगन्त प्रमोदमान मानुषे कृपा कटाक्षि धोरणी निरुद्ध दुर्धरापदे क्वचिद्दिगम्बरे मनो विनोद मे तवस्तूनि जटाभुजङ्ग पिङ्गलस्फुरत्फला मणिप्रभा कदम्ब कुङ्कुमद्रव प्रलिप्त दिग्धदोमुखे मदान्ध सिन्धुरस्फुरत्तगुत्तरीय मेदुरे मनो विनोदमद्भुतं विभूर्तभूत भर्तरि सहस्रलोचन प्रभृत शेषलेख शेखर प्रसोनदोलधोरणे विशोष्यराङ्घ्रिपीठभो भुजङ्गराजमालया निबद्धजाटजूटका श्रियै चिराय जायतां चकोरबन्धुशेखर ललाट चत्वरज्ज्वलद्धनञ्जय स्फुलिङ्गवा निवेदवञ्जदायकं नमं निलिम्पनायकं सुधामयूखलेखया विराज्यमानशेखरम् महाकपाल संपदे शिरोजटालमस्तु न कराल भाल पट्टिका धगद्धगद्धगज्ज्वला धनञ्जयाहुते कृत प्रचण्ड पञ्चसायके धराधरेन्द्र नन्दनी कुचग्रचित्रपत्रिका प्रकल्पनैकशिल्पने त्रिलोचने रतिर्मम नवीन मेघमण्डले निरुद्ध दोर्धरस्फुरत् कुहूरसेतनेत्तम प्रबद्धबन्धकन्धर निलिम्प निर्झरिधरस्तनोत कृत सिन्धुरा कलानिधान बन्धुराश्रयं जगद्दुरन्धरा प्रफल्लनील पङ्कज प्रपञ्चकालिम प्रभा वलम्बिकण्ठकन्दले रुचि प्रबद्ध कन्धर स्मरच्चिदं पुरच्चिदं भवच्चिदं गजच्चिदं गजान्धकान्धगच्चिदं तमन्धकाचिदं भजे अखर्ब सर्वमङ्गला कला कदम्ब मञ्जरे रसप्रवाह माधुरे बिजम्बणा मधूर्तं स्मरान्तकं पुरान्तकं भवन्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजे जयत्वदीभ्रमिभ्रमं भ्रमं भुजङ्गमश्वदा विनिर्गमत्क्रमस्फुरत्करालभालहव्यवा धिमिद्धिमिद्धिमिद्धनं मृदङ्गतुङ्गमङ्गला।